प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम्। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम्। पञ्चमं स्कन्धमातेति षष्ठं कात्यायनीति सप्तमं कालरात्रीति महागौरीति चाष्टमम्। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम्। नवमं सिद्धिदात्री च नवदुर्गाः प्रकृतितः उक्तानि तानि नामानि ब्रह्मणेभ्यः महात्मनम्। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम्। अग्निनादैहमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयाताः शरणं गतः। विषमे दुर्गमे चैव भयाताः शरणं गतः। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकम्। कुष्माण्डेति चतुर्थकम्। कुष्माण्डेति चतुर्थकम्।